श्री द्वादशज्योतिर्लिङ्गस्तोत्रम् सौराष्ट्रदेशे विशदेतिरम्ये ज्योतिर्मयं चन्द्रकलावतंसम् भक्ति प्रदानाय कृपावतीर्णम् तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिशृङ्गे तुलाद्रितुङ्गे विमुदा वसन्तम् तमर्जुनं मल्लिकपूर्ववेकम् नमामि संसारसमुद्रसेतुम् अवन्तिकायां विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थम् वन्दे महाकालमहासुरेशम्। कावेरिकानर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्दात्रिपुरे वसन्तम् ओङ्कारमीशं शिवमेकमीडे पूर्वे त्वरे प्रज्वलिका निधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरे स्थिरम्ये विभूषिताङ्गं विविधैश्चभोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे च तटे रमन्तम् सम्पूज्यमानं सततं मुनीन्द्रे सुरासुरैर्यक्षमहोरगाढ्ये केदारमीशं शिवमेकमीडे सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकमासुनासं प्रयाति तं त्र्यम्बकमीशमीडे सुताम्रपर्णी जलराशियोगे निबाध्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी साकिनिकासमाजे निसेव्यमानं पिसितासनेश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्यविशालकेस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं विष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मय द्वादशलिङ्गकानां
शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजेच्च इति श्रीद्वादशज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्।